शरण्या त्रिभुवन धन्या सुरमुनिवंदित चरणा नवरस मधुरा कविता मुखरा स्मिति रुचि रुचिरा भरड़ा आसीना भव मानस हंसी कुंद तुहिन ससी धवले हर जड़ताम कुरु बुद्धि विकासम सित पंकज रुचि विमले ललित कलामयी ज्ञान विभामयी वीणा पुस्तक धारिणी मतिरास्तां नो तव पद कमले अयि कुण्ठा विषहारिणी जय जय हे भगवती सुरभारती तव चरणों प्रणमामः। धन्यवाद महोदय। जी महोदय आप बताएं। सादरं भवत्यै धन्यवादं निवेदयामि। तत्रस्थे अस्ते प्रस्तावितं वक्तुं वागतीर्थैः समागतानां स्वागतार्थं च अस्माकं वरिष्ठप्रशिक्षिकां शैक्षणिकमार्गदर्शिकां डॉक्टर स्तुति गोस्वामी महोदयां निवेदयामि। डॉक्टर स्तुति महोदय। 059 धन्यवादः। मूकं करोति वाचालं पङ्गुं लङ्घते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधव। सर्वेभ्यः नमो नमः। अद्य अस्माकं परं सौभाग्यं यत् उत्तरप्रदेश संस्कृत संस्थानस्य प्रचलितायाः अस्याः गृहे गृहे संस्कृतम् इति योजनायाः षष्ठं चक्रस्य सामूहिक उद्घाटन सत्रं समायोज्यते। अस्मिन् उद्घाटन सत्रे उपस्थितानां भवतां सर्वेषां हार्दं स्वागतमस्ति। सत्रस्य अस्य प्रेरणादातृरूपेण प्रशासनिकः डॉक्टर दिनेश मिश्रः, निदेशकः विलय श्रीवास्तवः, योजना प्रमुखः भगवान सिंह चौहानः, प्रशासनिक अधिकारी जगदानंद झा, प्रशिक्षण प्रमुखः सुधीष्ट कुमार मिश्रः, संयोजनं ये अकुर्वन् ते सर्वे अपि पदाधिकारिणः, योजना समन्वयकाः डॉक्टर अनिल कुमार गौतमः, सत्र परिकल्पकाः धीरज मैठाणी, दिव्यरंजनः, राधा शर्मा च समये समये कक्षाणां निरीक्षणं ये कुर्वन्ति ते सर्वे अपि निरीक्षणकर्तारः अत्र वर्तन्ते। समेषामपि विद्यमानानां भवतां भवतीनां च स्वागतम् अभिनन्दनं च करोमि अहम्। उत्तरप्रदेश संस्कृत संस्थानेन सञ्चाल्यमाना एषा कार्ययोजना उत्तर प्रदेश शासनाधीना महत्वाकांक्षी योजना अस्ति। अस्याः योजनायाः उद्देश्यं सम्पूर्ण प्रदेशे अस्मिन् संस्कृतभाषायाः प्रचारः प्रसारः अस्ति। योजनायां संस्थानद्वारा नियोजिताः प्रशिक्षकाः सर्वान् बालान् तेषां विद्यालयं गत्वा संस्कृतं पठितुं प्रेरयन्ति। अस्याः योजनामाध्यमेन विद्यालयेषु प्रतिमासे 12 दिवसीयस्य सरल संस्कृत भाषा शिक्षण शिबिरस्य सञ्चालनं भवति। अस्मिन् मासे अपि 56 प्रशिक्षकैः एषा योजना सञ्चालयिष्यते। एते प्रशिक्षकाः सर्वान् विद्यालयान् गत्वा आङ्गनवाडी केन्द्राणि गत्वा
सार्वजनिकानि सामुदायिकानि केन्द्राणि च गत्वा तत्र सर्वान् बालान् अभिभावकान् च सरलरीत्या संस्कृतं पाठयित्वा तान् सर्वान् संस्कृतं प्रति प्रेरयिष्यामि। एतदेव उक्त्वा अहं मम वाणीं विरम्यामि। धन्यवादः। भवत्यै धन्यवादं निवेदयामि बहुशः महोदय। संस्थान गौरव गाथां गातुम् अधुना महाराजगंजवास्तव्यां श्रीमतीम् अंजलिम् आकारयामि। अंजलि महोदय। अंजलि महोदय। अंजलि महोदय नास्ति। अन्यस्य नामाचार्यते। दीपिका इत्युक्ते अग्रे चलामि महोदय। संस्थान की हाँ अग्रे कारयतु। अग्रे कारयतु। अस्तु अस्तु महोदय। अस्तु। वैदुष्य मार्गदर्शने अस्मिन् परामर्शं प्रदातुं स्वकीय योजना प्रभारी प्रधान सहायकं श्री भगवान सिंह चौहान निवेदयामि। भगवान सिंह चौहान महोदय। अस्तु। वैदुष्य मार्गदर्शनेन यः सदैव संस्कृतं प्रसारयितुं च तत्परो भवति तादृशां व्याकरणज्ञं विद्वान्मान्य प्रशासनिकं जगन्नाथाचार्यां निवेदयामि। महोदय। अधुना महोदय अत्र न युक्तः। अस्तु। वक्तव्यं प्रदातुम् अधुना प्रशिक्षण समन्वयकं श्रीमन्तं धीरज मैठाणी वर्यां निवेदयामि। श्रीमान् धीरज महोदय। वन्दे संस्कृतमातरं। गृहे गृहे संस्कृतं मिति योजनायाः अस्मिन् मार्च मासीये चक्रे अत्र समुपस्थितानां भवतः सर्वान् अभिनन्द्य अभिवन्द्य च तावत् किञ्चित् वक्तुम् उपक्रमे। यथा नाम्ना एव ज्ञायते गृहे गृहे संस्कृतमिति। इयं योजना नित्यनिरन्तरम् अखिलेपि उत्तरप्रदेशे संस्कृतस्य प्रचारं तत्र प्राथमिकविद्यालये माध्यमिकविद्यालये निजी संस्थासु च कुर्वती अस्ति। तो अस्मिन् मार्च मासीय पर्याये अस्माकं 50 केन्द्राणि समग्रेपि उत्तरप्रदेशे प्रचलिष्यन्ति। एतदर्थं सर्वेपि सर्वेषामपि केन्द्राणां ये अध्यक्षाः सन्ति ते अभिनन्दनार्हाः सन्ति। सत्रेऽस्मिन् मध्ये अस्माकं निदेशक महोदयानां व्यस्तता कारणेन तेषाम् अत्र अस्माभिः समयः न प्राप्तः। सद्य एव उत्तरप्रदेशे पवित्रस्थले प्रयागराजस्य 45 दिवसीयस्य महाकुम्भस्य समापनम् उत्तरप्रदेश सर्वकारस्य अनुसारं तत्र 65 संख्यककोटिभ्यः अधिकाः जनाः तस्मिन् भागम् अगृह्णन्। एषः विश्वविक्रमः यत् यस्मिन् एतादृशे विशालजनसमूहे धार्मिक आस्थया सह प्रतिभागं जनाः अकुर्वन्। न केवलं पौराणिकानि धार्मिकानि कारणानि अपि तु खगोलीयानि कारणानि अपि सन्ति। पौराणिकविश्वासानुसारं
देवाः राक्षसाः अमृतं प्राप्तुं समुद्रमन्थनं कुर्वन्ति तस्मिन् समये गङ्गायाः आगमनम् अत्यन्तम् अधिकं भवति यस्य एकं कारणम् एतदपि भवति यत् प्रयागराजे गङ्गया यमुनया च सह सरस्वत्या अपि मेलनं भवति धार्मिक सनातन धर्म अद्यापि श्रद्धाया आध्यात्मिकायाश्च धर्मस्य च जनाः अपि सन्ति एतादृशा एव महाकुम्भे से अन्तर्गतमेव बहुविधाः संस्कृतकार्यक्रमाः अस्मिन् महाकुम्भे अभवन् तस्मिन्नेव क्रमे अस्माकम् उत्तरप्रदेश संस्थानपरतया व्याख्यानमालानाम् आयोजनम् अपि जातम् तस्यैव अन्तर्गतम् एतत् मार्च मासीयं चक्रमपि अद्य आरभ्य प्रवर्तते अस्मिन् चक्रे यद्यपि बहुत्र विद्यालयेषु परीक्षाकारणेन बहूनि केन्द्राणि तत्र एतावता न लब्धानि परन्तु प्रायेण 40 केन्द्रेषु एतत् अद्य प्रारभते अनेन सह एव एतद् वित्तीयवर्षस्य अन्तिमम् एतत् चक्रं सम्यक्तया सञ्चालिता भविष्यति तदर्थं सर्वे अपि भवन्तः तत्र सन्नद्ध भूय एतत् चालयन्तु अस्माकं निदेशक महोदयानां कथनमस्ति यत् अस्माकं शिक्षकाः तत्र पूर्ण उत्साहेन एतद् एतां योजनां सोत्साहं चालयेयुः येन एषा योजना इतोपि सफलीभूय अधिकान् जनान् तावत् लाभं प्रदातुं सहकारी भूयात् अथ च अस्माकं देशे एकं तत्र वृत्तं जातं यत् संसदि संस्कृतभाषा विरुद्धं वक्तव्यं दत्वा दक्षिणभारतस्य कर्णाटकराज्यस्य राजनैतिकदलस्य DNK इति सांसदात् कलानिधिमारणेन न केवलं संस्कृतभाषायाः अपमानं कृतम् अपि तु सम्पूर्ण भारतस्य सांस्कृतिकपरम्परागत आस्थायाः उपरि आक्रमणं विहितम् दयानिधि कथयति यत् देशे संस्कृतस्य ज्ञानं जनानां संख्या नगण्या अस्ति अतः संस्कृतस्य संसदीय भाषायाः प्रयोगः न करणीयः अस्माकं संसदि यानि कार्याणि भवन्ति तेषां कार्याणाम् उल्लेखः बहुविध भाषासु भवति ये भाषा यासां भाषाणां तत्र अङ्गीकारः भवति तासां भाषाणां संसदि विहितानां कार्याणाम् उल्लेखः तत्र क्रियते तस्मिन्नेव क्रमे तत्र संस्कृतस्यापि आरम्भः जातः अस्ति भवन्तः अपि दृष्टवन्तः अस्माकं यत् संविधानमस्ति तद् समग्रतया संस्कृतेन अनुदितमस्ति यद् अस्माभिः समूहे अपि चर्चितमासीत् तस्मिन्नेव क्रमे संस्कृतस्य संसदीय भाषायाः प्रयोगः न करणीयः इति दयानिधिमारणेन यत् प्रतिपादितं तेन 14 वर्षेभ्यः पूर्वतनानां सर्वकारीय प्रदत्तानाम् आधारेण यद् वक्तव्यं दत्तं तत् पूर्णतया असत्यं भ्रामकञ्च विद्यते संस्कृतस्य विश्वविद्यालयः अद्यत्वे देशे सहस्रं विद्यालयाः महाविद्यालयाः गुरुकुलानि ग्रामाः च सर्वदा स्थापिताः सन्ति विदेशेष्वपि संस्कृतस्य अध्ययनं प्रति जनाः आकृष्टाः भवन्ति उत्तराखण्ड राज्यस्य द्वितीयभाषा संस्कृतमस्ति तो सांसदस्य कलानिधिमानस्य एतस्य यत् अविवेकी वक्तव्यस्य विरोधः समग्रेपि देशे जायमानः अस्ति समग्रे देशे महता प्रमाणेन जनाः तस्य विरोधं कृतवन्तः देशस्य प्रतिष्ठित संस्कृत विश्वविद्यालयानां कुलपति संस्कृत विद्वांसः शिक्षाविदः स्वविरोधं प्रकटितवन्तः अथ च उपर्युक्त प्रसंगे संस्कृत प्रेमिणः स्वैकतां प्रदर्शितवन्तः भाषा विशेषज्ञाः अपि मन्यन्ते यत् एतादृशस्य प्रकरणस्य मूल विषयः देशस्य जनसमूहः कियत्या गंभीरतया तत्र संस्कृतं प्रति स्वीयं चिन्तनं स्वीय मनस्सु स्थापयति तत् किञ्चित् अस्माभिः विचारणीयम् संस्कृत भाषां प्रति स्वकर्तव्यं निर्वहन् अस्माकं
देश निर्वहद्भिः अस्माकं देशस्य वासिभिः विषयेऽस्मिन् गम्भीरतया चिन्तनं नूनमेव करणीयं। तदा एव अस्य देशस्य आत्मा तदात्म्यं यत् संस्कृतभाषा न्यायं प्राप्स्यति। एतादृशं वृत्तम् अस्माकं देशे किमर्थं घटितं भवति? अस्माकं लक्षशः जनैः चिताः विधायकः तन्माध्यमेन सांसदः सा तादृश प्रामाणिक जनाः यदा संसदि एतादृशं भाषणं संस्कृतं प्रति ददाति तदा अस्माभिः संस्कृत छात्रैः, अस्माभिः संस्कृत शिक्षकैः, अस्माभिः संस्कृत संस्थाभिः, अस्माभिः संस्कृत विद्यालयैः, अस्माभिः संस्कृत महाविद्यालयैः, अस्माभिः संस्कृत विश्वविद्यालयैः, अस्माभिः संस्कृतेन सम्पृक्तैः एकं चिन्तनं विधातव्यम्। एतादृश महान् जनः कथम् एतादृशं भाषणं दातुं शक्नोति? तदीयं यत् नाम अस्ति दयानिधि, तदपि संस्कृतस्यैव संस्कृत व्याकरण व्युत्पत्ता एव तत्र व्युत्पन्नः स्य नाम अस्ति दयानिधि। तो एतादृश जना यदा भाषते तदा अस्माभिः किञ्चित् आत्ममूल्यांकनं करणीयं। वयं कति शिक्षकाः स्मः? ये गृहे गृहे संस्कृत योजनान्तर्गतं कार्यं कुर्मः। अस्माकं गृहे संस्कृतम् अस्ति वा? पूर्वं मम बालः संस्कृतं पठति वा? मम पिता संस्कृतं पठति वा? मम गृहे ये सन्ति ते संस्कृतेन वदन्ति वा? भाषा मृता इति कदा कथ्यते? यदा तस्यां भाषायां सम्प्रेषणं न भवति, वाग्व्यवहारः न भवति। तो अस्माभिः एकं चिन्तनं करणीयमस्ति। अस्माकं संसदि यद् घटितं तद् अस्माकं देशस्य कोणे कोणे प्रतिदिनं जयते। संस्कृतेन सम्पृक्ताः जनाः समाजे उपेक्षिताः भवन्ति। किमर्थं? ते संस्कृतेन न वदन्ति। तो अस्माभिः एतत् गृहे गृहे योजना एषा या संकल्पना अस्माकं मान्यस्य निदेशक महोदयस्य अस्ति, सा संकल्पना अस्माभिः साकारीकरणीया। केन्द्रे छात्राः सरलरीत्या कथम् अस्माभिः बोधयितुं शक्यन्ते, सा कल्पना अस्माभिः मनसि निधाय एतत् चक्रम् अस्य वित्तवर्षस्य बहु सम्यक्तया समापनीयं, येन अस्माकम् अग्रिमं यद् वर्षम् आगतमस्ति 2025-2026 तमे वित्तीय वर्षे वयम् इतोपि सोत्साहेन कार्यं करिष्यामः। दयानिधि मारण सदृशाः रक्तबीजाः अस्माकं भारतदेशे भारतस्य प्रतिष्ठे द्वे संस्कृतं संस्कृतिस्तथा यद् भारतस्य कृते उच्यते तादृशाः रक्तबीजाः अत्र न उत्पद्येरन्। तादृशं प्रयत्नं वयं सर्वे अपि कुर्मः। स्वीयान् छात्रान् प्रेरयेम, ते गृहं गत्वा संस्कृतेन वार्तालापं कुर्युः। एवं संस्कृतमयं परिवेशं वयं संस्कृतमयस्य परिवेशस्य निर्माणं वयं कुर्मः। एतदेव अस्य सत्ये अस्मात् सत्रात् प्रेरणां स्वीकृत्य वयं सर्वे अपि पूर्वसज्जां विधाय एतत् चक्रं सोत्साहं सञ्चालयेम इत्येतदर्थं भवन्तः नूनमेव एतत् करिष्यन्ति। भवद्भ्यः शुभकामनां प्रदाय अहं तावत् विरमामि। जयतु संस्कृतं, जयतु भारतं। सादरं धन्यवादाः। नमो नमः। म्यूट् अस्ति भवती। क्षम्यताम्। धन्यवादः महोदय। भवतः अमृततुल्यवाचोभिः वयम् आप्लाविताः अभवाम। अधुना अहं योजनासमन्वयकं डॉक्टर अनिल गौतम महोदयं सर्वेषां धन्यवादं कर्तुं प्रार्थयामि। वंदे संस्कृत मातरम। टीचर्स को बता दिए, बाल पिता ने भेजा। टीचर्स को बता दिया। बता दिया उनको। जी जी जी। भेज देंगे। हाँ अभी बस थोड़ा सा एक मीटिंग है बस। वंदे संस्कृत मातरम। सर्वप्रथमं प्रातः स्मरणीया वाग्देवीं नत्वा उत्तर प्रदेश संस्कृत संस्थानेन संचाल्यमाना गृहे गृहे संस्कृतम इति योजना अंतर्गता
सरल संस्कृत भाषा शिक्षण कक्षाणां मार्च मासीयं षष्ठचक्रस्य अद्य उद्घाटन सत्रं वर्तते। अभिनव भारते अस्मिन् वस्तुतः बह्व्याः भाषाः प्रचलिताः सन्ति, परञ्च तत्र एकराट्रूपेण या भाषा अस्ति सा संस्कृत भाषा एव वर्तते। अत्र सर्वप्रथमम् उत्तर प्रदेश संस्कृत संस्थानस्य निदेशकवर्याः येषां प्रेरणया येषां परिश्रमेण च एषा योजना प्रतिपदं प्रतिक्षणम् अग्रे सरति, तादृशाः निदेशकवर्येभ्यः अहं धन्यवादं व्याहरामि। ततः परम् उत्तर प्रदेश संस्कृत संस्थानस्य वरिष्ठ प्रशासनिक अधिकारिणः श्रीमन्तः दिनेश मिश्र महाभागाः ये समये समये आगत्य अस्माकम् उत्साहवर्धनं कुर्वन्ति एव। अतः महोदयेभ्यः अपि अहं सादरं वाक्पुष्पेण धन्यवादं ज्ञापयामि। ततः परम् उत्तर प्रदेश संस्कृत संस्थानस्य प्रशासनिक अधिकारिणः श्रीमन्तः जगदानंद झा महोदयाः ये संस्कृत भाषायाः प्रचाराय प्रसाराय च अहर्निशं संलग्नाः सन्ति, दिग्विचक्षणाः सन्ति। तादृशाः जगदानंद झा महोदयेभ्यः अपि सादरं धन्यवादं ज्ञापयामि। ततः परम् अस्याः योजनायाः प्रभारिणः श्रीमन्तः श्री भगवान सिंह चौहान महाभागाः येषाम् आशीर्वादेन येषां प्रेरणया एषा योजना इदानीं प्रचलति एव। तादृशः योजना प्रभारिणेभ्यः श्रीमन्तः श्री भगवान सिंह चौहान महाभागेभ्यः अहं सादरं धन्यवादं विज्ञापयामि। सत्रे अस्मिन् विराजमानाः सन्ति अस्माकं प्रशिक्षण प्रमुखाः श्रीमन्तः धीरज मैठानी महाभागाः ये स्वस्य अमूल्य क्षणं प्रदाय अस्माकम् उत्साहवर्धनं कुर्वन्ति, समये समये अस्माकं दिशानिर्देशनम् अपि कुर्वन्ति। तादृशः श्रीमद्भ्यः धीरज मैठानी महाभागेभ्यः अपि धन्यवादं व्याहरामि। ततः परं सत्रे अस्मिन् स्वागत भाषणं कृतवद्भ्यः डॉक्टर स्तुति गोस्वामी महोदयाभ्यः अपि सादरं धन्यवादं ज्ञापयामि। ये योजनायां स्वस्य समयं प्रदाय अस्माकम् उत्साहवर्धनं कुर्वन्ति एव। ततः परं
मंच संचालनम कृतवती करोति सुरभि चौधरी झांसीतः। संस्थान गीतिकां कृतवती अंजलि त्रिपाठी महाराजगंजतः। अथ च सरस्वती वंदनां कृतवती सीमा शुक्ला। एतेभ्यः सर्वेभ्यः अहं धन्यवादं विज्ञापयामि। येषां परिश्रमेण येषां संघर्षेण एषा योजना अग्रे सरति। सर्वेषां कृते अहं धन्यवादं ज्ञापयामि। ततः परम् उत्तर प्रदेश संस्कृत संस्थानतः अस्माकं कर्मचारिणः सन्ति। शन्तनु मिश्र महाभागाः, शिवम गुप्त महाभागाः, अन्ये च ये अस्माकं प्रधानाचार्याः सन्ति, प्रबन्धकाः सन्ति, अस्माकं प्रशिक्षकाः सन्ति। सर्वेषां कृते अहं धन्यवादं विज्ञाप्य स्वकीय वाणीं विरवामि। जयतु संस्कृतं, जयतु भारतम्। म्यूट अस्ति। धन्यवादं कृतवतामहं हृदयं धन्यवादं विहरामि। सम्प्रति शान्ति मन्त्राय गाजियाबाद वास्तव्यं गीता वसिष्ठ भगिनीं निवेदयामि। गीता भगिनी। कोऽपि अन्य करोतु। यदि ऐसा नास्ति कोऽपि कर्तुं शक्नोति। पूर्णं महोदय। पूनम महोदय आह्वयतु। पूनम भगिनी। गरुण महोदय। महोदय। शांति मंत्रं कृत्वा समापनीयम्। अस्तु महोदय। अच्छा, पूनम सिंह अस्ति? पूनम सिंह अस्ति। ग्रामे ग्रामे नगरे नगरे विलसतु संस्कृतवाणी। सदने सदने जन जन वदने जयतु चिरं कल्याणी। सत्यशील सौंदर्य समीरा ज्ञान जला गति सारा। कल कल चल चल प्रवहतु दिशि दिशि पावन संस्कृत धारा। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। सर्वेषां शुभं भवेत्। सर्वेभ्यो नमो नमः। धन्यवादः। धन्यवादः भगिनी। सर्वेभ्यो नमो नमः। सर्वेभ्यो नमो नमः। काश्चन सूचनाः सन्ति। एतत् सत्रम् अत्यन्तं कुशलतया सञ्चालितवती सुरभि महोदयायै धन्यवादाः। अथ च भवद्भ्यः सूचना अस्ति भवतां कृते। अस्माभिः येषां वर्गः एतावत्पर्यन्तं